भक्तामर प्रणति मौलिमणि प्रभाणा मुद्योतकमदलिति पापितमोवितानं सम्यक् प्रणम्य जिनिपादयुगम युगादा वालम्बनं भविजलीपतितां जनानां यः संस्तुतः सकलिवाङ्मय तत्त्वबोधा तुद्भूते बुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैः जगत्कृतय चेत्तिहरैरुदारैः स्तोषे किलाहमपि तं प्रतिमं जिनेन्द्रम् बुद्ध्या विनापि विबुधार्चिते पादपीठे स्तोतुं समुद्यतिमतिर्विगतत्रिपूहम् पालं विहाय जलसंस्थितमिन्दुबिम्बे मन्यः क इच्छति जनैः सहसा ग्रहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्किकान्तान् कस्तेषमः सुरगुरुप्रतिमोऽपि बोध्या कल्पान्तिकाले पवनो तत्नकृचक्रं को वा तरीतुमलिमम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्तिवशान्मुनीशे कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगीन्द्रं नाभ्येति किं निजशिशोः परिपालनार्थम् अल्पश्रुतं श्रुतिवतां परिहासे धाम त्वद्भक्तिरेव मुखरीकुरुते बलान् माम् यत्कोकिलः किलिमधौ मधुरं विरौति तच्चामृचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणात् शमुपैति शरीरे भाजाम् आक्रान्ति लोकमलिनीलिमशेषिमाशु सूर्यांशु भिन्नमिव शाल्वरिमन्धिकारम् मत्वेति नाथे तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलद्युतिमुपैति ननूदबिन्दु आस्तां तवस्तवनिमस्ति समस्ति दोषम् त्वत्सङ्कथापि जगितां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभेव पद्माकरेषु जलजानि विकासे भाञ्जी नाद्यद्भुतं भुवने भूषणे भूतिनाथ भूतैर्गुणैर्भुवि भवन्तिमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किमिवा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तिमनिमेष विलोकनीयम् नान्यत्रितोषिमुपयाति जनस्य चक्षुः पीत्वा पयः शशिकलद्युतिदुग्धसिन्धो क्षारं जलं जलनिधिर्सितुं क इच्छेत् यः शान्तिरागरुचिभिः परिमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्रणवः पृथिव्यां यति समानिमपि रमण हि रूपमस्ति वक्त्रं क्वति सुरनरोरगनीत्रिहारी निशेष निर्जित जगद्रितयोऽपिमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरी भवति पाण्डुपलाशकल्पम् सम्पूर्णे मण्डले शशाङ्किकलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमीकम् कस्तान्निवारयति सञ्चरितो यथेष्टम् चित्रं किमत्र यदि ते त्रिदिशाङ्गिनाभिर्नीतं मनागपि मनो न विकारि मार्गम्
कल्पान्तिकाले मरुता चलिता चलीन किं मन्दिराद्रिशिखिरं चलितं कदाचित् निर्धूमिवर्तिरपवर्जित तैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोधरोदर निरुद्ध महाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धिकारम् गम्यं न राहुवदनस्य न वारिदानां विभ्राजति तव मुखाब्जिमनल्पकान्ति विद्युतयज्जगत्पूर्वशशाङ्कबिम्बम् किं शर्वरीषु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमः सुनाथ निष्पन्निशालिवनिशालिनि जीवलोके कार्यं कियज्जलधरैर्जलिभारनम्रै ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजः स्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचित् शकले किरणाकुलेऽपि मन्ये वरं हरिहरादय इव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमीति किं वीक्षितेन भविता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिं प्राचीर्दिग्जनयति स्फुरदंशुजालं त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णिममिलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणिमीश्वरीमनन्तिमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममिलं प्रविदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीरशिविमार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्ते भुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलिभूषणाय तुभ्यं नमस्ते जगतः परमेश्वराय तुभ्यं नमो जिनिभवोदधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निर्वकाशत् यामुनीश दोषैरुपात् विविधाश्रय जातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चैरशोकतरुसंश्रितमुन्मयूख मा भाति रूपममिलं भवितो नितान्तम् स्पष्टोल्लिसत्किरणमस्ततमोवितानम् बिम्बं रविर्विपयोधरि पार्श्ववर्ति सिंहासने मणिमयूखशिखा विचित्रे विभ्राजति तव वपुः कनिकावदातम् बिम्बं वियद्विलसिदंशुलितावितानम् तुङ्गोदयाद्रिशिरसीव सहस्ररश्मि कुन्दावदाति चलिचामरि चारुशोभम्
विभ्राजति तविव वपुः कलिधौतिकान्तम् उद्यच्छशाङ्कशुचिनिर्झरिवारिधार मुच्चैस्तटं सुरगिरिर्विशाति कौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैः स्थितं स्थगिति भानुकर प्रतापम् मुक्ताफलप्रकरजाल विवृद्धशोभम् प्रख्यापयत्रिजगतः परमेश्वरत्वम् गम्भीरितारिरविपूरितदिग्विभागस् त्रैलोक्यलोकशुभसङ्गमविभूतिदक्षः सधर्मिराजजयघोषणघोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी मन्दारि सुन्दरि नमेरु सुपारिजात सन्तानिकादिकुसुमोत्कर वृष्टिरुद्धा गन्धोद्बिन्दुशुभमन्दमरुत्प्रपाता दिव्या दिवः पतति देवचिसां ततिरिवा शुम्भत्प्रभावलये भूरि विभाविभूस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरि निरन्तर भूरि सङ्ख्या दीप्त्या जयत्यपि निशामपि सोम सौम्याम् स्वर्गापवर्ग्यगमि मार्गविमार्गणीष्टः सधर्मि तत्त्वकथनैकपटुस्त्रिलोक्याः दिव्ये ध्वनिर्भवति देविशदार्थ सर्व भाषा स्वभावे परिणामगुणैः प्रयोज्यः उन्नीन्द्रिहीमिनविपङ्कजपुञ्जकान्ति पर्युल्लसन्नखिमयूखशिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रधत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति इत्थं यथा तव विभूतिरभूज्जिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभादिनकृतेः प्रहितान्धिकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि श्रुतन्मदाविलविलोलिकपूलमूल मतभ्रमद्भ्रमरिनादविवृद्धिकोपम् ऐरावताभ्रमिभिमुत्थतिमापि तन्तम् दृष्ट्वा भयं भवति नो भवेदाश्रितानाम् भिन्नेभिकुम्भिगलिदुज्ज्वले शोणितात् मुक्ताफलप्रकरे भूषितभूमिभागः बद्धक्रमः क्रमे गतं हरिणाधिपोऽपि नाक्रामति युगाचले संश्रितं ते कल्पान्तिकाले पवनोद्धते वह्नि कल्पम् दावानलं ज्वलितमुज्ज्वलिमुत्स्फुलिङ्गम् विश्वं जिघत्सुमिव सम्मुखमापतन्तम् त्वन्नाम कीर्तनि जलं शमयत्यशेषम् रक्ते क्षणं समधिकोकिलकण्ठे नीलम् क्रोधोद्धतं फणिनिमुत्फणिमापितन्तम् आक्रामति क्रमयोगेन निरास्त्रिशङ्कस्त्वन्नामिनागिदमिनी हृदि यस्य पुंसः वल्गत्तुरङ्गगजगर्जित भीमनाद माजौ बलं बलिवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापवेद्धम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति कुन्ताग्रभिन्नि गजशोणिति वारिवाह वेगावतारितरिणातुर्योध भीमे युद्धे जयं विजित दुर्जय जीय पाक्षास्त्वत्पादे पङ्कजवनाश्रयिणो लभन्ते अम्भोनिधौ शुभित भीषण नक्रचक्र पाठीन पीठ भयदोन्वणे वाग्नौ रङ्गतरं शिखरस्थित यानि पात्रास्त्रासं विहाय भवतः स्मरणात् व्रजन्ति
उद्भूत भीषणि जलोदरि भारि भुग्ना शोचां दशामुपि गताश्च्युतजीविताशा त्वत्पादे पङ्कजरजो मृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा आपादिकण्ठे मुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिघृष्टिजङ्घा त्वन्नामि मन्त्रिमनिशं मनुजाः स्मरन्तः सद्यः स्वयं विगते बन्धे भया भवन्ति मत्तद्युपेन्द्रमृगिराजिदवानलाहि संग्रामे वारिधि महोदरि बन्धिनोत्थम् तस्याशु नाशमुपयाति भयमभियेव यस्तावकमस्तवमिमं मतिमानिधीते स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पां धत्ते जनो य इह कण्ठगतामजस्रम् तं मानितुङ्गिमविशासमुपैति लक्ष्मीः तं मानितुङ्गिमविशासमुपैति लक्ष्मीः तं मानितुङ्गिमविशासमुपैति लक्ष्मीः।